आत्मप्राणानायिन्यां तत्कंद्रक्षाण्यां केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय मुहूर्ते आद्य ब्रह्मणः द्वितीय परार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बोद्वीपे भरतवर्षे भरतखण्डे मेरुः दक्षिणदिग्भागे श्रीशैलस्यां नैऋत्यप्रदेशे कृष्णाकावेर्योर्मध्यमप्रदेशे तमस्तदेवता ब्राह्मण हरिहर गुरुचरणसन्निधौ अस्मिन् वर्तमानेन व्यावहारिकचान्द्रमानेन स्वस्ति श्री क्रोधिनाम संवत्सरे उत्तरायणे शिशिर ऋतौ माघमासे कृष्णपक्षे चतुर्दशिन्यां वासरस्तु सौम्यमासयुक्तानां महाशिवरात्रि महापर्वदिन समये शुभनक्षत्र शुभयोग शुभकर्ण एवं गुणविशेषण विशिष्टायां शुभतिथौ अस्यां यजमानस्य देवताभ्यो नमः ओम् अस्य श्रीमान् श्रीमतः गोत्रोद्भोष्यां कश्यपगोत्रोद्भोष्यां श्रीनिवासरावनामदेश्यां तस्य धर्मपत्नीः लक्ष्मीबाईनाम्न्याः भरद्वाजनामदेश्यां सुप्रजानाम्न्याः सकुटुम्बानां पैडिपालगोत्रोद्भोष्यां रवीन्द्रनाथनामदेश्यां तस्य धर्मपत्नीः लक्ष्मीप्रसन्ननाम्न्याः उभयोगर्भसम्भूतस्यां चिन्मयीनामदेश्यां पल्लवीनाम्न्याः लक्ष्मीनरसिंहनामदेश्यां रङ्गनाथनामदेश्यां माधवीनाम्न्याः सह कुटुम्बानां शुक्राचार्यपुत्रोद्भवस्यां शारदाबाईनामदेश्यां भास्कररावनाम्न्याः कामेश्वरीबाईनाम्न्याः देवदत्तारावनामदेश्यां तन्वितरावनाम्न्याः सकुटुम्बानां बालगोत्रोद्भवस्यां नागभूषणनामदेश्यां वेङ्कटलक्ष्मणाम्न्याः मुरलीनामदेश्यां विमलादेवीनाम्न्याः गणहितानामदेश्यां वेणुनामदेश्यां किरण्मयीनामदेश्यां साई आशिषनाम्न्याः सकुटुम्बानां गोत्रोद्भवस्यां श्रीनिवासनामदेश्यां नागमनमनाम्न्याः साई कार्तिकनामदेश्यां देवी प्रसन्ननामदेश्यां शिवम्मानामदेश्यां सकुटुम्बानां भरद्वाजगोत्रोद्भवस्यां भवनकुमारनामदेश्यां वैदेहीनाम्न्याः तन्विकानामदेश्यां भुवनकार्तिकानाम्न्याः कमलनयनामदेश्यां श्रीवाणीनाम्न्याः सकुटुम्बानां कडिण्डगोत्रोद्भवस्यां नागमनामदेश्यां नागराजनाम्न्याः नन्दमनामदेश्यां लक्ष्मीसहस्रनाम्न्याः साईमिथुलनामदेश्यां साईकार्तिकनाम्न्याः सकुटुम्बानां पैडिपालगोत्रोद्भवस्यां लक्ष्मीदेवमनामदेश्यां षण्मुखनागराजनाम्न्याः विजयदुर्गनामदेश्यां साईकार्तिके मुकुन्दरायुडनामदेश्यां लोकां शवल्यनामदेश्यां सकुटुम्बानां सह कुटुम्बानां काशीगोत्रोद्भवस्यां शङ्कररावनामदेश्यां परिमलानाम्न्याः चिन्मयीनामदेश्यां द्वितिश्रीनाम्न्याः सकुटुम्बानां वाळ्ळदि काशीगोत्रोद्भवस्यां श्रीकान्तनामदेश्यां रम्यानाम्न्याः भार्गवरामनामदेश्यां सह कुटुम्बानां सुपन्नंदरु अस्माकं मम सह कुटुम्बानां क्षेम स्थैर्य धैर्य वीर्य विजय अभय आयुः आरोग्य ऐश्वर्य धनधान्य अभिवृद्धि सिद्ध्यर्थं मम धर्म अर्थ काम्य मोक्ष चतुर्विध फल पुरुषार्थ सिद्ध्यर्थं श्रीमन् महा गणाधिपति देवता सहित अन्नपूर्ण समेत काशी विश्वेश्वर स्वामी देवता लघुन्यास पूर्वक एकवार रुद्राभिषेक पूजांच प्रार्थना पूजांच संकल्प
विधानेन ब्राह्मण सहायेन आचरिष्ये नमः श्री महाशिवरात्रि महापर्वदिन लिंगोद्भव काल समये श्री अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवता प्रीतिकर पंचामृत अभिषेक पूजांच करिष्ये श्री अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवता श्री अभय आंजनेय स्वामी देवता सकल अनुग्रह फल प्रसाद सिद्ध्यर्थम మనసులో నమస్కారం చేసుకోండి స్వామికి ఆంజనేయ స్వామికి ఈశ్వరుడికి తదంగా కలశారాధనం చ కరిష్యేద్ కలశాం గంధపుష్పాక్షతేరభ్యర్చ్య కలశం దోపరిహస్తం నిధాయ కలశస్సముఖే విష్ణుః కంఠే రుద్రస్సమాశ్రితః మూలే తత్ర స్థితా బ్రహ్మా మధ్యే మాతృగణా స్మృతాః ఇక్షోత్సాగరా సర్వే సప్తద్వీపా వసుంధరా ఋగ్వేదో ధైర్వేదస్సామవేదోక్తధర్వణः అంగైస్తస్యైతా సర్వే కలశాం వసుమాశ్రితా आयां तु देव पूजार्थं दुर्दक्षेकारकाः गंगे यमुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधिं कुरु कलशोदकेन पूजाद्रव्याणि सम्प्रोक्ष देवानां सम्प्रोक्ष आत्मानां सम्प्रोक्ष सर्वाणि स्थलानि अपवित्र पवित्र वा सर्वावस्थाङ्गितो विवां यस्परेत् पुनरेकाक्षं वाक्याभ्यन्तरस्थितिः सर्वेण स्थलानि सुखिनोर्भवन्तु आदौ निर्विघ्नेन परसमवाप्त्यर्थं श्रीमन्महागणाधिपतिदेवता प्रीत्यर्थं यावश्शक्तिध्यानमावाहनादि षोडशोपचारपूजां च करिष्येत् అందరూ మనస్సులో ఓం గం గణపతయే నమః అనుకుంటూ ఓం సుముఖస్యేకదంతస్య కపిలోగజకర్ణికः లంబోదరస్య వికటో విఘ్నరాజో గణాధిపः धूमकेतुर्गणाध्यक्ष पालचन्द्रो गजानन वक्रतुण्ड शूर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशेतान्नामानि पडे शृणुयादपे विद्यारम्भे विवाहे शाप्रमेशे निर्गमे सदा सङ्ग्रामे सर्वकार्येषु विघ्नस्तनजायते श्रीमन्महागणाधिपतिदेवताभ्यो नमः ॐ भद्रं कर्णेभिः शृणुयाम देवाः भद्रं पश्येमाक्षप्रियजत्राः स्थिरैरङ्गैः सुष्ठुवागुन्दस्तनोभिः वशेम देवहितं निधायुः स्वस्ति न इंद्रो वृद्धश्रवाः स्वस्ति न पूषा विश्ववेदाः स्वस्ति नस्तारक्षोरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ओम शांति शांति शांतिः ओम नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तलंबोदराय एकदन्ताय विघ्नविनाशिने शिवसुताय श्रीवरदमूर्तये नमो नमः श्रीमन्महागणाधिपतिदेवताभ्यो नमः ओम ध्यायामि ध्यानं समर्पयामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे शुद्धाचमनीयं समर्पयामि तदङ्गा कलशोदकेन क्षीरेण स्नापयामि दग्धा स्नापयामि आज्येन स्नापयामि मधुना स्नापयामि शर्करया स्नापयामि अलङ्करणादिगन्धान् धारयामि गन्धद्वारां दुरादर्शां नित्यपुष्टां करीषिणीं ईश्वरीं सर्वभूतानां त्वामियो बह्वये श्रियं श्रीगन्धान् धारयामि आयनीते परायणे दुर्वारोहन्तपुष्पिणि हरदास्या पुण्डरीकाणि समुद्रस्य गृहाणां धुमे हरिद्राचूर्णसंयुक्तं कुङ्कुमादिप्रबलद्रव्याणि समर्पयामि तदङ्गा पुष्पैः पूजयामि ओं सुमुखाय नमः ओं एकदन्ताय नमः ओं कपिलाय नमः ओं गजकर्णिकाय नमः ओं लंबोदराय नमः ओं विकटाय नमः ओं विघ्नराजाय नमः ओं धूमकेतवे नमः ओं गणाध्यक्षाय नमः ओं पालचन्द्राय नमः ओं शूर्पकर्णाय नमः ओं हेरम्बाय नमः ओं स्कन्दाग्रजाय नमः ओं मूषकवाहनाय नमः ओं मोदकहस्ताय नमः ओं श्री परसिद्धिविनायकस्वामिने नमः नानाविध परिमलपत्रपुष्प अक्षतान् समर्पयामि तदङ्गायति धूपमाग्रापयामि
అసలు అప్పలు ఇసుకో धूपमाग्रापयामि धूपमाग्रापयामि साज्यं द्रवत्संयुक्तं मह्नाजोदितं मया गृहाणमङ्गलं दीपं त्रैलोक्यं दिविरावः पत्यादेवं प्रेक्ष्यामि देवाय परमात्मने ग्राहिमानरकाद्घोरा दिव्यज्योतिर्नमोऽस्तुते साक्षात् दीपं दर्शयामि धूपदीपानन्तरमध्येर्मुखे आचमनीयं समर्पयामि गङ्गा फलोदकस्नानम् ముందుగా पर्णेर्याः अबलापुष्पायाश्च पुष्पिणेः बृहस्पतिप्रसूदास्तानं चन्द्वकुम्मसः फलोदकस्नानं समर्पयामि नारिकेलफलोदकस्नानं समर्पयामि ताम्बूलं फलं सुवर्णपुष्प दक्षिणान् समर्पयामि तदङ्गा कदलीफलनैवेद्यं नैवेद्यं ॐ भूर्भुवस्वः ओम तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम सत्यमृतेन वर्षञ्चामृतावस्तनमसि ओम प्राणाय स्वाहा ओम अपानाय स्वाहा ओम ज्ञानाय स्वाहा ओम दानाय स्वाहा ओम समानाय स्वाहा मध्ये मध्ये उदकपाणीं समर्पयामि हस्तप्रक्षालयामि पादप्रक्षालयामि शुद्ध आचमनीयं समर्पयामि अघोरेभ्यो इति नीराजनं दर्शयामि ఒకసారి అది కదా గంట వాడను अघोरेभ्यो इति नीराजनं दर्शयामि अघोरेभ्यो इति नीराजनं दर्शयामि ओम तत्पुरुषाय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ति प्रचोदयात् ओम नैयमात्रं मुदःपूर्णं ज्ञानद्रव्योत्साहेति एकदा ब्रह्मणमुपहरति एकदैव यजमानाय स्तेजो ददाति आनन्दकर्पूरनीराजनं दर्शयामि नीराजनानन्तरं रक्षान् धारयामि नमस्करोमि गणेश महाराज की जय। पुनः पूजां च करिष्येत् चित्रमाच्छादयामि चामराभ्यां वेदयामि नित्यं दर्शयामि गीतं श्रावयामि समस्तान्दोलिकमावाहयामि समस्तराजोपचार शक्तोपचार भक्तोपचार मानसोपचार दैवोपचार पूजां समर्पयामि यस्य स्मृत्या जना मोक्षां तपः पूजां क्रियायिषु न्यूनं सम्पूर्णमच्युतं मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपायिपूजितं मया देवा परिपूर्णं ततस्तेन ध्यानमावाहरादि षोडशोपचार पूजान् भगवान् सर्वात्मकः श्रीमन्महागणाधिपतिदेवता सुप्रीता सुप्रसन्न वरदा भवन्तो भ्रमन्तु చెప్పండి అందరూ వక్రతుండ మహాకాయ కోటి సూర్య సమప్రభ నిర్విఘ్నం కురు మే దేవ సర్వకార్యేషు సర్వదా శ్రీమన్మహాగణాధిపతిదేవతాభ్యో నమః ఓం గణపతి ప్రసాదం శిరసాం గృహ్ణామి
ततंगा श्री अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः। రాండి మళ్ళీ ఎవరన్నా ముగ్గురు నలుగురు ओम अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः। ओम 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 अस्य श्री रुद्राध्याय पृष्ठ महामंत्रस्य अघोर ऋषिः अनुष्टुप्छन्दः संघर्षणमूर्ति स्वरूपो योऽसावादित्य परमपुरुषः रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्री सांब सदाशिवप्रसाद सिद्ध्यर्थे जपे विनियोगः। ओम अग्निहोत्रात्मने अंगुष्ठाभ्यां नमः। दर्शपूर्णमासात्मने दर्शनेभ्यां नमः। चातुर्मास्यात्मने मध्यमाभ्यां नमः। निरोढ पशुबन्धात्मने नामिकाभ्यां नमः। ज्योतिष्टोमात्मने कनिष्ठकाभ्यां नमः। सर्वकृत्वात्मने करतलकरपुष्टाभ्यां नमः। अग्निहोत्रात्मने हृदयाय नमः। दर्शपूर्णमासात्मने शिरसे स्वाहा। चातुर्मास्यात्मने शिखायै वषडो। निरोढ पशुबन्धात्मने कवचाय हुं। ज्योतिष्टोमात्मने नेत्रत्रयाय वौषडो। सर्वकृत्वात्मने अस्त्राय भटो। भूर्भुवस्वरामिति दिग्बन्धः। ध्यानम् అందరూ మీ యొక్క కోరికలు చెప్పుకొని మనసులో స్వామి నమస్కారం చేసుకోండి. మన గుడి విషయం కూడా దాంతో ఓం ఆపాతాళ నమస్తలాందభువన బ్రహ్మాండమావిస్ఫుర జ్యోతిస్ఫాటికలింగ మౌళివల సత్పూర్ణేందుమాంతామృతైః అస్తోకాప్లుతమేకమేషమనిషం రుద్రానువాక అంజపన్న ధ్యాయే దీప్సిత సిద్ధయే ధ్రువపదం విప్రోభిషింజే శివం బ్రహ్మాండ వ్యాప్త దేహావసతి హిమరుజా భాసమానా భుజంగైః कंठे काला कबर्दा कलित शिशुकला स्कंदकोदंड हस्ता त्रिक्षा रुद्राक्षमाला सुललित वपुष शांभवा मूर्ति भेदा रुद्रा श्री रुद्रसूक्त प्रकटित विभवान प्रियस्तिंद सौख्यम। ओम संच मे मयंच मे प्रियंच मे कामस्य मे सौमनसस्य मे भद्रंच मे श्रेयश्च मे वसश्च मे यशश्च मे भगश्च मे द्रविणंच मे यन्ताच मे धत्ताच मे क्षेमश्च मे धृतिश्च मे विश्वश्च मे महश्च मे संविश्च मे ज्ञात्रंच मे सोश्च मे प्रसोश्च मे धीरंच मे लयंच मे अर्कंच मे अमृतंच मे एक्ष्पंच मे नामयश्च मे जीवातुश्च मे दीर्घायुक्तंच मे नमित्तंच मे भयं च मे शयनंच मे सुषाच मे सुदिनंच मे। ओम शांति शांति शांति। अंदर पलकटम शुद्ध स्फटिक संकाशम शुद्ध विद्या प्रदायकम शुद्धम पूर्णम चिदानंदम सदाशिवम अहम भजे त्र्यंबकम यजामहे सुगंधिम पुष्टिवर्धनम उर्वारुक निबंधना मृत्योर्मुक्षीय अमृतात् सर्वमंगल मांगल्ये शिवे सर्वार्थ साधिके शरण्ये त्र्यंबके गौरी नारायणी नमोस्तुते। नमस्कार अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवताभ्यो नमः। ओम अक्षिंतल पारमठं మీద వేడి ఓం నమః శివాయ అనుకుంటూ ముందుకు జరగండి. కూర్చొని చిన్నగా స్వామి మీద నీళ్లు పోస్తూ ఉండాలి. ఓం నమః శివాయ అనుకుంటూ మీరందరూ ఒక్కొక్కరు ఒక్కొక్క గ్లాస్ పెట్టండి. అందరూ వచ్చి చూస్తారు.
हरिः ओं नमो भगवते रुद्राय ओं नमस्ते रुद्रमण्यबहुतोधैषवे नमः नमस्ते अस्तु तन्मने बाहुभ्यां तते नमः ज्ञातैष शिवतमा शिवं भगवते तनः शिवाशरव्या यातवदया रुद्रमणया याते रुद्रशिवातनोर याते रुद्रशिवातनोरघोरापापकाशिने तयानस्तनवासन्तमया गिरिशन्ता विजागसेः या विषङ्गिरिशन्तहस्तेऽभिवर्षस्तवे शिवाङ्गिरित्रजां गुरुमाहितं सेः पुरुषं जगत् शिवेन वचसा त्वागिरिसाच्चावदामसि यदा नः सर्वविद्यगतेक्ष्पगं सुमना असद अद्यवो ददतिवक्त्राः प्रथमो दैव्याभिषक् अहेगस्सर्वाञ्जम्बयन् सर्वास्ते धान्यः असौ यस्ताम्रो अर्णवदवभ्रस्वमङ्गलः ये चेमागुं रुद्राभिलो दिक्षुस्तुजा सहस्रतो वैशाखं येन येमहे असव्यावसर्पतिनीलग्रीवाविलोहितः उदयनं गोपा अदृषण्णदृषण्णतः आर्यः उदयनं विश्वाभूतानि दृष्टो मृडजातनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मेढसे अदो येहस्य सत्त्वानोऽहं देभ्यो पुरन्नमः प्रमुञ्चतन्मनस्वो भयोरार्नियोर्जां यास्तते हस्तैशवः परादा भगवो वप अवदत्यतनस्वगुं सहस्राक्षस्वदेशते निशीर्यशिल्यानामुखा शिवो नः सुमना भव विद्युन्दनुक्कवर्तिनो विशिल्यो बाणवागुं मुदा अनेसन्नस्येषव आभुरस्य निषङ्गतिः यातेः धर्मेडुष्टमहस्ते भगवदेतनः अयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते स्वायुधायानादुताय दृष्टवेः उभाभ्यामुदते नमो बाहुभ्यां तव तन्मने हरितेहन्मनो हेतिरस्मान् ऋणक्तु विश्वतः अधो यैष दिस्तवारे अस्मिन्निते हितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्रयम्बकाय त्रिपुरान्तकाय विकासकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः ॐ नमो हिरण्यवाहवे सेनान्ये युजां दवतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां मदये नमो नमः सस्मिञ्जिराय कृषेमदे पतीनां मदये नमो नमो बब्लशाय व्याधिनीन्नानां मदये नमो नमः हरिकेशाय भवेतिने पुष्टानां मदये नमो नमो बहुस्ते जगतां मदये नमो नमः रुद्राय तदाग्ने क्षेत्राणां मदये नमो नमः सुताय हन्त्याय वनानां मदये नमो नमः रोहिताय सपदये वृक्षाणां मदये नमो नमः मन्त्रिणीयवाञ्जाय यक्षाणां मदये नमो नमः भुवन्तर्यवारवस्पदाय औषधीनां मदये नमो नमः उच्चैर्कोशाय गन्धे देवतीनां मदये नमो नमः कृष्णमेधाय दावते सत्तनां मदये नमः नमः सहमानाय व्याधिनीनां मदये नमो नमः ककुबाय शङ्किने तेनानां मदये नमो नमः निशङ्किने निजपते तस्कराणां मदये नमो नमः वञ्जदेवरि वञ्जदेवस्तायिनां मदये नमो नमः निचेरवे वृजरायारण्यानां मदये नमो नमः सुखाभिभ्यो जिगाकिं सज्ञोमुष्टतां मदये नमो नमः सुमध्यो नक्तन्द्रभ्य प्रकृन्तानां मदये नमो नमः पुष्णेशने गिरिधराय गुञ्जानां मदये नमो नमः इषमध्यो धन्वानेभ्यस्तु नमो नमः धन्वानेभ्यः प्रतिददानेभ्यस्तु नमो नमः आयुष्यभ्यो विश्वभ्यस्तु नमो नमः स्वभ्यो विद्युद्भ्यस्तु नमो नमः आसीनेभ्यः शयानेभ्यस्तु नमो नमः स्वभद्यो जागृद्भ्यस्तु नमो नमस्तिष्ठभ्यो दावद्भ्यस्तु नमो नमः सभाभ्यः सभापतिभ्यस्तु नमो नमः अश्वेभ्यो अश्वपतिभ्यस्तु नमः नमः व्याधिनेभ्यो विविधेभ्यस्तु नमो नमः गुणाभ्यस्तृगम्मदेभ्यस्तु नमो नमः वृत्तेभ्यो वृत्तपतिभ्यस्तु नमो नमः व्रातेभ्यो व्राजपतिभ्यस्तु नमो नमः गणेभ्यो गणपतिभ्यस्तु नमो नमः विरोधेभ्यो विश्वरोधेभ्यस्तु नमो नमः महद्भक्षुलकेभ्यस्तु नमो नमः हृदेभ्यो हृदेभ्यस्तु नमो नमः रथेभ्यो रथपतिभ्यस्तु नमो नमः सेनाभ्यः सेनानिभ्यस्तु नमो नमः क्षत्रभ्यः संग्रहेतृभ्यस्तु नमो नमः नक्षभ्यो रथकारेभ्यस्तु नमो नमः कुलालेभ्यः तन्मारेभ्यस्तु नमो नमः बुन्दिष्टेभ्यो निषादेभ्यस्तु नमो नमः ईशकृभ्यो धर्मकृभ्यस्तु नमो नमः मृगैभ्यश्वनिभ्यस्तु नमो नमः श्वभ्यश्वपतिभ्यस्तु नमः नमः भवाय च रुद्राय नमः शर्वाय च पशुपतये नमः नीलग्रीवाय च त्रिकण्ठाय नमः कवज्रे च युक्तकेशाय नमः सहस्राक्षाय च शतधन्मने नमो गिरिजाय च विष्टाय नमो मेढुष्टमाय च जपते नमो तस्वाय च वामनाय नमो बृहते च वर्षे च नमो वृद्धाय च मृत्कुने च नमो अग्र्याय च प्रथमाय नमो आशवे च शीघ्राय च शीघ्राय च नमो ऊर्म्याय च वस्कुन्याय च नमो सौतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो पूर्वजाय च प्रजाय च नमो मध्यमाय च वैवाय च नमो जगुन्याय च बुद्ध्याय च नमः सोभ्याय च प्रतिसभ्याय च नमः याम्याय च क्षेम्याय च नमः उर्वज्याय च कल्याय च नमः श्लोक्याय च सान्याय च नमः वन्याय च रक्षाय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेनाय च सुलताय च नमः शूराय च विन्दते च नमः
वर्मिणे च वरोधने च नमो विमले च कवचने च नमो श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दुष्प्रवेश प्रमुषाय च नमो दूताय च प्रहिताय च नमो ऋषिङ्गिने च सुमते च नमो नमस्तेक्षे च वे चाय धिने च नमः स्वायुधाय च सुधन्वने च नमो सुत्याय च बत्याय च नमो घाट्याय च नेत्याय च नमो सूर्याय सरस्याय च नमो नाद्याय च झण्डाय च नमो गोप्याय च वट्याय च नमो वर्षाय च नमो मेघ्याय च विद्युत्याय च नमो ईद्रियाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय च हरं हर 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 नमस्तोमाय च रुद्राय च नमस्ताम्राय च हरं हर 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 नमस्तोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमस्कन्धाय च भगवतये च नमः उग्राय च भीमाय च नमः देवदाय च दूरेवदाय च नमः हन्त्रे च हरिये च नमः उत्सेभ्यो हरिकेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेज्याय च गूर्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च नमः दार्याय च लाध्याय च नमः शिष्याय च वेन्याय च नमः सिगत्याय च प्रवाक्याय च नमः हिरण्याय च प्रवध्याय च नमः किकुंसिलाय च क्षयनाय च नमः कवर्धनाय च प्लस्तये च नमः गोष्ठ्याय च गुप्त्याय च नमः सल्व्याय च गेह्याय च नमः काट्याय च नमः परेष्ठाय च नमः कृतव्याय च नमः वेष्ट्याय च नमः पाकुंसव्याय च रहस्याय च नमः शुष्क्याय च हत्याय च नमः लोप्याय च लप्याय च नमो ऊर्म्याय च सूर्म्याय च नमो प्रणाय पर्णसज्जाय च नमो अग्रमाणाय च भिक्तदे च नमो अक्षितदे च प्रक्षितदे च नमो वक्तिर्केभ्यो देवानागं हृदयेभ्यो नमो विक्षिणकेभ्यो नमो विचिन्वत्येभ्यो नमः अनिर्हतेभ्यो नमः अनिवत्येभ्यः द्रावे अन्तदस्पतिर्निर्लोहिताम् येषां पुरुषाणाम् येषां पशूनां माभिर्मानः येषां किञ्जनाममद याते रुद्रशिवा तनो शिवा विश्वाः भेषजे शिवा रुद्रस्य भेषजे जिज्ञानोमृतजीवसे इमागमुद्राय तपसे कवद्दिने क्षयद्वीराय प्रपरामहे मतिं यधानः समषद्विपदे चतुष्पदे विश्वं पुष्टं रामे अस्मिन्नरात्रं वृडानो रुद्रोदनो वयस्कृक्षेद्वीराय नमसा विदेवते यच्चं जयोश्च मनिरायुधे पिता तदस्यामातमरुद्रप्रणीतौ मानवमहान्तवतमानोर्भगं मानवक्षं तवतमानमुक्षितम् मानवदेह्य पितरं मोदमातरं प्रियामानस्तन्वो रुद्ररीर्षः मानस्तोके तनये मान आयुषमानो घोषमानो अश्वेषु रीर्षः वीरान्मानो रुद्रभावितो वदेर्ह विश्वन्तो नमसा विदेमते आरात्य गोग्न उतपूर्वशक्तेक्षेद्वीराय नमस्मे ते अस्तो रक्षाच नो अजतदेव प्रोक्षिताच नः शर्म यच्च द्विपर आह स्तुहे श्रुतं दत्तसुतं युवानं मृगन्नभीमौपहत्वमुग्रम् रुडाचरित्रे रुद्रस्समानोऽन्यन्ते अस्मिन्नुपबन्धु सेनाः परिणो रुद्रस्य हेतुर्वणक्तपरद्वेष्यस्य दुर्मद्रगायोः अवस्थिरामगभद्भस्तनुष्यमेध्वस्तोकाय तनयाय मृडय मेढष्टमशिवतमशिवो नः सुमना भव परमे वृक्षाय धन्यधाय कृत्रिं वसानाचर्मनागं विप्रदागहे विकिरितविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रहम्येत योन्यस्मन्निपबन्धुताः सहस्राणि सहस्रदा बाहुस्तव एतयः तासा वेशानो भगवः प्राचीनां काकृति सहस्राणि सहस्रशो ये रुद्रादिभूम्यां तेषां सहस्रयोजने वदन्वानि जन्मसि अस्मिन् हत्यर्नवे अन्तरिक्षे भवादे नीलग्रीवा शतकण्ठा शर्वाः दक्षमाचरा नीलग्रीवा शतकण्ठा जिवगुमरुद्रा उपस्थिताः ये वृक्षे तस्मिन् दिना नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विसिकासक्तमद्दिनः ये अन्येषु विविद्यन्ति पात्रेषु पिबतो जनानो ये बधाम्बरक्षय ऐलभृदायुव्युधः ये तीर्थानि प्रचरन्ति सुखाविन्दोनि शङ्किनः ये यजामन्दस्य भोजामन्दस्य दिशो रुद्रावितस्तरे तेषां सहस्रयोजने वदन्मानि जन्मसि अस्मिन् हत्यर्नवे अन्तरिक्षे भवादि नीलग्रीवा श्रुतिकण्ठा शर्वा दक्षमाचरा नमोऽस्तु रुद्रेभ्यो ये पृथिव्यां ये अन्तरिक्षे ये दिवि येषामन्नं माधवर्षमशमस्तेभ्यो दश प्राचेर्दशदक्षिणा दश प्रजेतेर्दशो देजेर्दशो स्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं जिष्णो यश्च नाद्वेष्टिसम्भोजं वेददामि ॐ त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात् यो रुद्रो अग्नौ यो अक्षय योषधीश यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टिः यस्विषुसुतन्वायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेसौ मनसाय रुद्रम् नमो विद्देवमसुरं तुवस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजो जगुंशुभाभिमर्शनः
एते सहस्रमयितं भाषा मृत्योर्मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानव यजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा ओम नमो भगवते रुद्राय विष्णवे मृत्युर्मे पाहि प्राणानां वृन्दिरसरुद्रोमा विशान्तकः तेनान्येन आप्यायस्व सदा शिवोम् ओम शांति शांति शांतिः ओम आंजनेय ఓం యస్తే అందరు చేయబట్టుకోండమ్మా అక్కడి నుంచి అందరు చేయబట్టుకోండి మనస్సులో అందరూ ఓం ఆంజనేయాయ నమః అనుకుంటూ ఉండండి ఓం అభయాంజనేయ స్వామి దేవతాభ్యో నమః ఓం ఆంజనేయాయ విద్మహే వాయుపుత్రాయ ధీమహి తన్నో హనుమత్ ప్రచోదయాత్ మనోజం మారుతతుల్యవేగం జితేంద్రియం బుద్ధిమతాం వరిష్టం వాతాత్మజం వానరయూధముఖ్యం శ్రీరామదూతం శిరసా నమామి ओम अभयांजनेय स्वामी देवताभ्यो नमः यस्ते मन्यो विदद्वज्रस्सायकसहभोजः पुष्यते विश्वमानशको साह्यामदासमार्यं त्वया आयुजा सहस्रतेन सहसा सहस्पदा मन्युरिन्द्रो मन्युरेव सदेवो मन्युर्होता वरुणो जातवेदाः मन्युं विषयीलजयमानशेर्याः पाहिनो मन्यो तपसा सजोषाः अभेः मन्यो तपसप्तवीयान् तपसा युजावहे जुहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसून्वा भरात्वं नाः त्वं हिमन्याभिभूत्योजास्वयं भूर्वामो अभिमातिशाः विश्वजर्षणिः सहुरिः सहावानस्वोजः वृतनासुदेः अभागः सन्नवपरे एतो अस्मित्तव कृत्वा तवशस्य प्रजेतः तन्त्वा आमन्यो अकृतुर्जिहीलाहं स्वातनोर्बलदेयाय मेहि अयं ते अस्युपमेह्यराजप्रदेशीनाः सहुरे विश्वदायः मन्यो वज्रिण्णविमावामभृत्साहनावा दस्योरुदज्योत्यामे अभिब्रेहि दक्षिणदो भुवा मेधा वृत्राणि जङ्घावा भूरि जहोमिदे धरणमध्वमग्रमुपां सुप्रथमापि भावा त्वया आमन्यो सरधमारुजान्दहर्षमानासो दृशिता मरुत्वा दिग्मेशव आयुधा संसृजाना अभिप्रियन्तु नरो अग्निरूपाः अग्निरवमन्योत्विषतः सहस्वसेनाम्नियन्नाः सहुरे हूतयेति हत्याया शत्रून् विभजस्य वेदवोजोमिमान् विमृदो अनुतन्वा सहस्वमन्यो अभिमातिमस्मे रुजन् बृहन् वेहि शत्रून् उग्रं ते पाजोनन्वा आरुरुद्रे वशीं वशं नयसयेकजित्वम् एको बहूनामसि मल्यवीलितो विषं युधमे संशिशादि अकृत्य रुक्ताय आयाजवायं द्युमन्तं मोषं विजयाय यकृण्महे विशेषकृदिन्द्रा आयुमानो प्रमोऽस्माकं मन्यो इवानवप्रोऽस्माकं मन्यो अधिपापमयः प्रियं ते नामः सहुरे गृणीमसि विद्वास्य सम्भ्रमो बभूत अभूत्या सहजवज्रसायकसहो विवर्षभिभूतामुत्तरं कृत्वा नो मन्यो सह मेत्येति महादनस्य पुरहोदः संवृजे संसृष्टं धनमुभयं समोकृत्मत्मस्तव्यं दत्ता आवरणस्य मन्युः वियं ददा आनाहृदयेषु शत्रवः पराजितासो अपनिलयन्ताम् ओम शांति शांति शांतिः श्री अभयांजनेय स्वामी देवताभ्यो नमः ओम श्रीमन्महागणाधिपतिदेवता अभयांजनेय स्वामी देवता अन्नपूर्णा समेत काशी विश्वेश्वर स्वामी देवता सकल अनुग्रहावल प्रसाद सिद्धिरस्तु परमेश्वर अनुग्रहावल प्रसाद सिद्धिरस्तु परमेश्वर प्रसादं शिरसां गृह्णामि नाम
పురుగులు ఉన్నాయి పనికిరావు. మీ ఎంతసేపు తెలుసా 35 మినిట్స్ పొద్దున్న. అనుకోలే ఇందాక అనుకున్నాం 9 గంటలకు 8:30 కూడా అనుకున్నాం చేయాలని చేద్దామన్నా సరే ఇక్కడ లేదు కదా ఇప్పుడు తెలిసిన వాళ్ళు అంటే 4-5 తీసుకున్నాను 8 నాకు తెలియదు షర్మంకులో మసాలాలు చెట్టు వీక్ వచ్చిన గణపతిని బాగా జరిగినావా అంకల్ 1.5 2 GB per day ఎంత సార్ 1.5 అంటే ఇంట్లో ఉంది వైఫై.